हरि ओम नमो नमः। नमो नमः महोदय। नमो नमः। आम् प्रारम्भं नमो भवेत्। नमः महोदय। ओम गजाननं भूतगणादिसेवितं कपित्थजम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवाने सहितं नमामि। नीलाम्बुज श्यामलकोमलाङ्गं सीतासमारोपितवामभागं पाणौ महासायकचारुचापं नमामि रामं रघुवंशनाथम्। अतुलितबलधामं हेमशैलोभदेहं धनुजवन् कृशानुं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि। सरस्वती वंदनाम करोतु। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्राविता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करा प्रभृतभे देवहि सदा बान्धिता सामं पातु सरस्वतीं भगवतीं निःशेषजाड्यापहां शुक्लां ब्रह्मविचारसार परमा माद्यां जगाद्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यन्धकारापहां हस्ते स्फाटिकमालिकां विदधति पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां बुद्धिप्रदां शारदाम्। ओम नमो नमः महोदय। नमो नमः। अब्दुल अस्तु, अद्य अग्रे चलामः द्वितीयस्तरीय संस्कृतभाषाशिक्षणस्य सद्यस्ककक्षायां भवतां सर्वेषां हार्दं स्वागतम्। ऑनलाइन इति स्थाने सद्यस्क, सद्यः अर्थात् तत्क्षणम्, यस्मिन् तत्क्षणं सचित्रं ध्वनिः गच्छति, तस्य नाम सद्यस्कः। तो सद्यस्क कक्षायां भवतां सर्वेषां हार्दं स्वागतम्। अन्य जनः सरस्वती वंदनां करोतु। इच्छते? आं महोदय। वदतु। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्राविता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करा प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा
शुक्लां ब्रह्मविचारसारपरमा माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहाम् हस्ते स्फटिकमालिकां विदधतीं पद्मासने संस्थिताम् वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां नमो नमः। अस्तु शोभनम्। एवमस्ति बौद्धिकसत्रे अपि अस्माकं पूर्वसज्जा भवेत्। यथा सरस्वती वंदना स्मरणे भवेत्, शांति मंत्र भवेत्, श्रीराम चंद्र कृपालु भजमन अथवा संस्कृतेन अस्ति रुद्राष्टकम्। तो रुद्राष्टकम् अपि उत्तमं। पुनश्च राम रक्षा स्तोत्रम् अस्ति। राम रक्षा स्तोत्रम् अपि स्मरणं कुर्युः। आम्। तो बौद्धिक सत्रे देशभक्ति गीत इत्यादि अपि कर्तुं शक्नुमः। संस्कृतस्य वर्तमानकाले प्रासंगिकता का अस्ति इत्यस्मिन् विषये अपि किमपि लिखतु। शिवताण्डव स्तोत्रं भवितुमर्हति। तो पुनः तो स्वमनसा एव अभ्यासं दिवसे करोतु। अत्र तु कक्षायाः पाठ्यक्रमः अधिकः अस्ति, अतः समयः न लभ्यते। पुनश्च हिंदी भाषाया अहं न वदामि, तस्मात् कारणात् अपि बहूनां बुद्धौ न आगच्छति, न ते अवगच्छन्ति अत्र किं वदति। अर्धम् अवगच्छति, अर्धं न अवगच्छति। पुनश्च शनैः शनैः अवगच्छति, परन्तु यदि अहम हिंदी भाषया व्यवहारं करोमि तो किं भविष्यति। हिंदी भाषायाः शब्दाः आगच्छन्ति, श्रवण संस्कारः संस्कृतस्य न्यूनः भवति। संस्कृतस्य श्रवण संस्कारः अस्माकं वर्धेत। एतस्मात् कारणात् एव संस्कृतेन सर्वैः वक्तव्यम्। शुद्धं वदतु अथवा अशुद्धं वदतु, परन्तु वदतु संस्कृतेन। तो प्रयासं करोतु। यत्र न आगच्छति हिंदी भाषया अपि मेलित्वा, यथा मकर संक्रांति अस्ति, कृषरः खिचड़ी, कृषरः कृषरः अर्थात खिचड़ी, तालव्यशः अस्ति कृषरः। तो कृषरः यथा भवति मिश्रित, मिश्रित भाषया अपि आरंभे प्रयोगं कुर्मः। परन्तु अग्रे शनैः शनैः अस्माकं विकासः भविष्यति, अस्माकं भाषा परिष्कृता भविष्यति। अतः उत्तमं लक्ष्यं स्वीकृत्य, उच्च लक्ष्यं स्वीकृत्य वयं चलामः। अस्माकं लक्ष्यं उन्नतं भवेत्। काठिन्यं तु भवति, बाधाः आगच्छन्ति, परन्तु बाधा भयात् वयं मार्गं न त्यजामः। बहवः भवन्ति समूह त्यजन्ति समूहं, तो समूहं त्यक्त्वा तेषां लाभः न भविष्यति। कारणमस्ति एतादृशं वातावरणम् अत्र न प्राप्नुवन्ति ते। सर्वत्र आङ्ग्लेन वदन्ति जनाः, आङ्ग्लभाषया अथवा हिंदी भाषया अथवा क्षेत्रीय भाषया। तो क्षेत्रीय भाषया यस्याः भाषायाः व्यवहारः अधिकः संजायते, तो तस्मादेव शब्दाः अपि अधिकाः आगच्छन्ति। पुनश्च तेषां शब्दभाण्डारः अपि वर्धते। अतः संस्कृतस्य एव अधिकाधिक अभ्यासः भवेत्। एतदर्थं एतत् मञ्चम् अस्ति एव।
तो अत्र आगत्य सर्वे संस्कृतानुरागिणः आगच्छन्ति, संस्कृतप्रेमिणः अत्र आगत्य परस्परम् अपि संस्कृतेन वार्तालापं कुर्युः। सप्तवादनात् पूर्वम् अपि अहं प्रयासं करोमि पादोन सप्तवादनात् यानी 45 वादनात् एव आरम्भः भवेत्। 15 निमेषाः 10 निमेषाः आगत्य जनाः स्व समाचारं वार्तालापं संस्कृतेन वदेयुः। अभ्यासं करोतु पूर्वसज्जा। पुनश्च प्रार्थना समयः भविष्यति, अग्रे कक्षा चलिष्यति। अन्ते 8 परं या समस्याः आगच्छन्ति तस्मात् तत्र तस्य विषये अपि प्रश्नं हिंदी भाषया अपि अथवा संस्कृतेन भविष्यति। तो पठामः वयम् अद्य सरस्वती वंदना। एक जनः अद्य उक्तवान् सरस्वतीं तु म न कथनीयमस्ति। सरस्वती अत्र पश्यतु प्रथम श्लोके सा मां पातु सरस्वती अर्थात प्रथमा अस्ति। पातु अर्थात रक्षा करें, रक्षतु। मां पातु, पातु लोट लकारे पा धातु रक्षार्थे। तो पा धातु अर्थात रक्षा करें, वह सरस्वती माँ, वह भगवती देवी सरस्वती मां पातु मुझको रखाएं, मेरी रक्षा करें। निःशेष अर्थात संपूर्ण, जाड्य अर्थात मूर्खता, अपहा अर्थात दूर करने वाली। तो जाड्यापहा निःशेष जाड्यापहा अपि प्रथमा, भगवती प्रथमा, सरस्वती प्रथमा, सा प्रथमा। पातु प्रथम पुरुषे एकवचनम, सा कर्ता, पातु क्रिया धातु, माम कर्म। तो अत्र वाक्य रचनायाम् अस्माकं ज्ञानं यथा भवति, तो यत्र कुत्रापि प्रिंटिंग दोषः भवति, मुद्रण दोषः, तत्रापि जानीमः स्वविवेकेन। पुनश्च लेखने दोषः, यथा माहेश्वरसूत्रे अत्र लिखितम् अस्ति ज व ग डदस्, वकार न अस्ति, ब अस्ति। ज ब, ज अर्थात तृतीय वर्णः, प फ ब तृतीय वर्णः, ग क ख ग तृतीय वर्णः, ज ब ग ड द त थ द द अस्ति। तो पंचवर्गाः सन्ति। प्रत्येकं वर्गे तृतीय वर्णानां समूहः अस्ति। जब गड दस, जब गड द पंच अक्षराणि। तो पंच अक्षराणि एकं सूत्रं माहेश्वरसूत्रे, अर्थात तृतीय वर्णानां वर्गीय तृतीय वर्णानाम् एकः समूहः अस्ति जब गड दस। तो एतादृशं ज्ञानं यदा भवति तदा दोषः कुत्र अस्ति वयं जानीमः। व नास्ति, ब अस्ति तृतीय वर्ण। यरलव अन्तस्थवर्णाः सन्ति, अतः तृतीय वर्ण मध्ये तेषां समावेशः न भविष्यति। एवं गणितवत् ज्ञानं, वैज्ञानिकं ज्ञानं वयं कदा प्राप्नुमः? यदा ध्यानेन पठामः, ध्यानेन शृणुमः। होते जब दस में 6 वर्ण है, 6 वर्ण है। जब 10 में 6 वर्ण है, ज ब ग ड द श 6 वर्ण है। तर्हि एतस्य उत्तरं सत्यं पाठक ददातु। अन्ते शॉर्ट किमर्थमस्ति? अंतिम संज्ञा वर्ण है जिसकी संज्ञा होती है हलंत्यम से। अतः पंचवर्णा हलंत वर्ण एव उपयोगी। सकारः हलंत वर्ण, अंतिम वर्णस्य उपयोगः न भवति। जब गड दश शकारस्य लोपः भवति, इत संज्ञकः शकार, इत संज्ञकः यदा भवति तस्य लोपः। अतः पंचवर्णाः एव आवश्यकाः। अग्रे चलामः।
वर्णानां परिभाषा पठतु। कः पठिष्यति? आम् महोदय। वदतु। वर्णपरिभाषा अक्षरं खलु वर्णस्य परन्नाम उच्यते बुधैः न अक्षरतीति परब्रह्म अक्षरन्दिभिरुच्यते। विद्वजनाः वर्णस्य परं नाम अक्षरम् इति कथयन्ति, तथा च यस्य न नाशो विद्यते तस्य नाम अक्षरं सुधीयः वदन्ति। उत्तमम्। तो विद्वज्जनाः वर्णस्य अपरं नाम अस्ति। अग्रे अक्षरम अर्थात यस्य क्षरणं न भवति, यथा ईश्वरस्य क्षरणं न भवति। ब्रह्म इति इत्यस्य क्षरणं न भवति। अनादिनिधनं ब्रह्म। अक्षर विषये वाक्यपदीये भर्तृहरि महोदय उक्तम् अस्ति, अनादि यस्य आदिः नास्ति। अनादि निधनं ब्रह्म, यस्य न जन्म भवति, यस्य न मरणं भवति, विनाशः न भवति। तो अनादि निधनं ब्रह्म। अक्षरम अर्थात यस्य क्षरणं न भवति तस्य नाम अक्षरम। अक्षरम खलु वर्णस्य अपरम अर्थात द्वितीयं नाम। बुधैः उच्यते, विद्वद्भिः उच्यते। न क्षरति न नश्यति इति परब्रह्म अक्षरम। परब्रह्म नाम अस्ति, पर्यायवाची नाम अक्षरस्य नाम अस्ति परब्रह्म। परब्रह्म अक्षरम धीभिः अर्थात सुधीभिः विद्वद्भिः उच्यते। विद्वद्जनैः कथ्यते कि अक्षरम तु परब्रह्म स्वयमेव परब्रह्म अस्ति। तो त्रिषष्टिः अथवा चतुष्षष्टिः वर्णाः अथवा अक्षराणि भवन्ति संस्कृते। तो वयम् अग्रे पठामः। पठतु। संस्कृत वर्णमालायां वर्णाः पाणिनीय शिक्षायां दृश्यते। वदतु हर्ष पांडे। संस्कृत भाषायां विद्यमानानां वर्णानां संख्या विषये पाणिनीय शिक्षायां दृश्यते। तद् यथा त्रिखदिष्टश्चु खष्टिर्वा वर्णा सम्भूते मते मताः। प्राकृते संस्कृते चापि स्वयं प्रोक्ताः स्वयंभुवाः। तो एवमस्ति। त्रिषष्टिः अर्थात 63, चतुष्षष्टिः 64, वा अर्थात अथवा वर्णा अक्षराणि शंभुमते शंभोः मते शंकरस्य मते शिवस्य मते माहेश्वरस्य मते मताः मान्याः। प्राकृत भाषायां संस्कृते संस्कृत भाषायां च अपि स्वयंभुवा स्वयं एते वर्णाः प्रोक्ताः प्रकृष्ट रूपेण उक्ताः। स्वयंभुवा स्वयमेव प्रोक्ताः। अग्रे त्रिषष्टिः चतुष्षष्टिः वर्णाः भवन्ति संस्कृत भाषायां।
कथं भवन्ति पश्यामः। स्वराः 21। स्वराः तो वयं जानीमः 13, परन्तु 9 कथं 8 कथं वर्धितम् अथवा 9 प्लुप्त लकार। प्लुत अग्रे पठामः। स्वराः ह्रस्व 5, दीर्घ 8, प्लुत 9 अर्थात 22 अपि भवितुमर्हन्ति। अत्र 21 लिखितमस्ति, 22 अपि भवन्ति स्वराः। तो व्यञ्जनानि 25। 33। अयोगवाः अनुस्वार विसर्ग दो जिह्वामूलीय उपधमानीय 4। 4 अयोगवाः कथ्यन्ते। यमाः 4 कथं कवर्गे पश्यतु, वेदेषु वर्णनं भवति कुं खुं गुं भुं इत्यादि अंतिम वर्ण न। स्वर कितने होते हैं? हाँ स्वर कितने होते हैं? 21। मम्मी मम्मी पहले वो हेलो हाँ पहले पकड़ माइक पकड़ बंद करके तब बात करें। हाँ स्वराः स्वयं राजन्ते इति स्वराः। स्वराणां परिभाषा भवति स्वयं शोभन्ते, राजन्ते अर्थात शोभन्ते इति स्वराः। 4 वर्णाः स्वराः। कीदृशाः स्वराः? ह्रस्व, पुनः लृ अपि अस्ति। ह्रस्व तो 5। भूमिका अग्रवाल लिखति कुं खुं गुं घुं अन्ते लिखितम् आसीत् यम वर्णाः। तो यम वर्णानाम् उदाहरणमस्ति। तो अ इ उ ऋ इति एते 4 वर्णाः ह्रस्व दीर्घ प्लुत। यदि 4 गुणितं 3 कुर्मः तर्हि 12 आगच्छति। अर्थात 4 अक्षराणि अ इ उ ऋ ह्रस्व दीर्घ आ इ उ ऋ एवं 4 अक्षराणि दीर्घ अक्षराणि। पुनश्च बहु विलंब कालात् त्रिगुणितः कालः समयः अपेक्षितः भवति। अ आ आह्वानं यदा कुर्मः दूरात्, कश्चित् व्यक्ति क्षेत्रे दूरम् अस्ति, अहम् आह्वानं करोमि। तो आह्वान समये वयं यदि बहुकालपर्यन्तम् अन्तिम वर्णस्य उच्चारणं कुर्मः तदा प्लुत स्वरस्य उच्चारणं भवति। तो ह्रस्व दीर्घ प्लुत त्रिविधाः स्वराः सन्ति, अर्थात 12। एक वर्धितं किम्? एक अक्षरम् अस्ति लृ, तो अर्थात 13। तो 13 स्वराः स्थूल रूपेण जानीमः। ए ऐ ओ आओ इति इमे वर्णाः 4 दीर्घ प्लुत भेदात्। तो अर्थात 8। अत्र 4 तु 4 वर्णाः दृश्यन्ते, परन्तु दीर्घ 4 प्लुत 4 अर्थात 8। तत्र 12 अत्र 8 एक लृ 21। अतः 21 स्वराः लिखितमस्ति। 8 ह्रस्व रूपं न दृश्यते। एकारस्य ऐकारस्य ओ औ इति 4 वर्णानां ह्रस्व रूपं न भवति।
केवलं दीर्घ भवति चत्वारि, प्लुत भवति चत्वारि, तो चत्वारि चत्वारि अष्ट अथवा अष्टौ, अष्ट अथवा अष्टौ गणना भवति। तत्र द्वादश अत्र अष्ट एक लृ न लिखितमस्ति, एकविंशति लृ अग्रे आगच्छति। लृकारो ह्रस्व एक एव इति मते केचन विद्वांसः स्वीकुर्वन्ति लृ ह्रस्व रूपम् एव प्राप्यते, दीर्घरूपं तु भवति एव न, परन्तु प्लुत रूपं भविष्यति। तो यदि ह्रस्व तो एकविंशति, इति मते लृकारः एक एव, संकलनया एकविंशतिः जाता, स्वर्णवर्णाः एकविंशतिः। अग्रे ह्रस्वस्वराः ऊ कालो ज्रस्व दीर्घ प्लुत, ऊ दीर्घ रूपम लिखितम अस्ति, अर्थात उ उश्च उश्च वह, अर्थात एक मात्रा कालः यदि उ भवति ह्रस्व तो उ द्विमात्रा कालः उ दीर्घ काल पर्यन्तं दीर्घाति अधिकं यद् भवति प्लुत भवति, दीर्घात् अपि अधिकं समयः यत्र आवश्यकः भवति। तत्र गणन लेखन काले त्रीणि लेखनीयम्, अ पश्चात् त्रीणि, इ पश्चात् त्रीणि, उ पश्चात् त्रीणि। तो मूल रूप पश्चात् त्रीणि त्रीणि अस्ति, आ पश्चात् त्रीणि, इ पश्चात् त्रीणि, उ पश्चात् त्रीणि, रि पश्चात् त्रीणि। तो त्रीणि लेखनेन ज्ञानं भवति, पाठकः अवगच्छति अत्र दीर्घकाल पर्यन्तम्, अर्थात त्रिगुणितः समयः अपेक्षते एतस्य अक्षरस्य उच्चारणे, उच्चारणकालः अधिकः अस्ति। तदा यदि मनसि निधाय एतत् ज्ञानं मनसि निधाय यदि उच्चारणं करोति तर्हि सत्यं शुद्धम् उच्चारणं कर्तुं शक्नोति। दीर्घस्वराणाम् उच्चारणे द्विगुणितः द्विमात्रा कालः आवश्यकः भवति। आ यदि दीर्घकाल पर्यन्तम् उच्चारणं न करोति तर्हि वैदिक मन्त्राः स्वफलं न ददति, अशुद्ध उच्चारणात् मन्त्राः व्यर्थाः गच्छन्ति। अतः संस्कृतेन यदि उच्चारणं वयं कुर्मः, उच्चारणे विशेष अवधानं भवेत्। व्यञ्जनानि ककाराद् आरभ्य मकार पर्यन्तं स्पर्श नाम्ना स्पर्श आख्या पंचविंशति वर्णाः सन्ति, अर्थात प्रत्येक वर्णे पंच पंच वर्णाः, पंचवर्गाः सन्ति, पंचगुणितं पंच समानं भवति पंचविंशति। तो पंचविंशति वर्णाः क ख ग घ च छ ज ञ ट ठ ड ढ थ थ प फ म, पंचविंशति वर्णानां नाम किं? स्पर्श वर्णाः। एतेषां वर्णानां नाम भवति क आरभ्य म पर्यन्तं कादयो मावसानाः स्पर्शाः, कादयो मावसानाः, अर्थात क आरभ्य म पर्यन्तं पंचविंशति वर्णानां नाम भवति स्पर्श वर्ण, स्पर्श व्यञ्जनम्, स्पर्श व्यञ्जनानि बहुवचन। अन्तस्थाः चत्वारः भवन्ति, य व र ल। अन्तस्थ वर्णाः कथ्यन्ते। यकारस्य उच्चारणं कुतः भवति? वकारस्य उच्चारणं कुतः भवति? उच्चारण स्थानमपि पठन्तु, ह्यस्तन पाठे आसीत्। रकारस्य उच्चारणं कथं भवति? ऋटु रसौणां मूर्धा, लृटु लसानां दन्ताः, लकारस्य दन्ताः, वकारस्य
दन्तोष्ठम हाँ अयकारस्य इचु साम तालु हाँ युचु यशानां तालु तो तालु अस्ति दन्तौष्ठम अस्ति मूर्धा अस्ति दन्ताः तो एतेषां वर्णानां नाम दन्तस्थवर्णाः दन्तस्थाः वर्णाः सन्ति पुनः ऊष्मवर्णाः के सन्ति स ख स फ ष ष स ष ष स एवं प्रकारत्रयमस्ति उच्चारणे ष ष स सरिता धनुष ओम नमः शिवाय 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 अर्थात हिंदी भाषा में शिवाय अतिरिक्त भवति उच्चारण में यदि अशुद्धम कुर्मः इसके सिवाय शिवाय ओम नमः शिवाय जिह्वा प्रयासं कुर्मः ओम नमः शिवाय जिह्वा का तालु भवति अर्थात मध्ये गच्छेत दन्तानां स्पर्शं कदापि न कुर्यात् तो ऊष्मवर्णाः भवन्ति ह ह अयोगवाः द्वौ अनुस्वार विसर्गौ द्वौ जिह्वा मूली उपध्मानीयौ द्वौ द्वौ चत्वारि अनुस्वार विसर्गौ अङ्गः इति द्वौ कफ इति कफाभ्यां प्रागर्ध विसर्ग सदृशौ इति द्वौ अर्थात द्वौ द्वौ चत्वारः ये अयोगवाः के भवन्ति येषां वर्णमालायां गणना न भवति वर्णमाला गणना याः बहिः भवन्ति परन्तु तेषां परिवार रूपेण एव स्वीकुर्मः वर्णमाला गणना मध्ये तो न आगच्छन्ति परन्तु व्यवहारे आगच्छन्ति ये प्रयोगं वहन्ति ये अनुस्वार विसर्गा इत्यादि चत्वारः ये प्रयोगं तु वहन्ति व्यवहारे आगच्छन्ति परन्तु तेषां गिनति गणना न भवति अतः तेषां नाम योगः नास्ति यस्य सः भवति अयोगः वर्णः अयोगः योगः न परन्तु वाहाः व्यवहारस्य वहनं कुर्वन्ति वर्गेषु आद्य चतुर्णां वर्णानां नाम यम वर्णः परन्तु अन्ते यदि पंचम वर्णः आगच्छति तदा कुम खुम गुम गुम घुम इत्यादि भवति नकारस्य पंचमे परे अर्थात वर्गेषु पंचमः वर्णः आगच्छति यदा तस्यापि सम्मेलनं कृत्वा पुनः वयं कुर्मः तो वेदेषु तेषां प्रयोगः दृश्यते पश्यतु एतेषां प्रयोगः वेदे भवति पठतु किं लिखितमस्ति हम पठामि गुं गुं घुं माहेश्वर सूत्राणि पुनः आगच्छन्ति दशमे ब भवेत् ज ब तु कः पठिष्यति अहं पठिष्यामि अन्य जनाः ये भयं कुर्वन्ति अहं वदामि तर्हि अशुद्धं भविष्यति अशुद्धं वदतु भयं न करोतु वदतु जितेन्द्र जी वदतु आम राम ऐ उड रिल रिक ए उंग ऐ औच यवरट लड यमंगड़ नम झभय घड़धस जबगड़दस खप छठ चट तव कपय सससर हल उत्तमम्
अन्यजनाः अहं वदामि महोदय वदतु। अयूण जिल्द्रिक एयोंग ऐ औच हयवरट नळ यमंगलनम झवय घडधस जवगणदश खफ छटत चटतव कपय सखसर फल। अन्यजनाः कोऽपि? अहं वदामि। वदतु। अ इ ऊण ऋ ए ओ अङ्ग ए औचः हयवरट लड यमङ्गलनम झभय घढधख जवगडदस खफ छठ थच चटतौ। हाँ। अपय सक हल। उत्तमं। तो चतुर्दश भवन्ति इति माहेश्वराणि सूत्राणि। लट्लकारः वर्तमानकालः यथा पठति भक्तः मन्दिरं गच्छति भक्तः मन्दिरं गच्छति तत्र किं करोति? भक्तः देवं वन्दते भक्तः तु वन्दते तो भक्तौ वन्देते तो भक्ताः वन्दन्ते। अर्थात बहुवचने रूपम भिन्नम एकवचने रूपम भिन्नम। तो भक्तः वन्दते भक्तः देवं वन्दते भक्तः कं वन्दते? उत्तरं ददातु। देवं वन्दते। देवं वन्दते। भक्तः देवं वन्दते। भक्तौ गुरुं वन्देते भक्तौ कं वन्देते? भक्तौ गुरौ वन्देते भक्तौ गुरुं वन्देते आचार्यं वन्देते। महोदय गुरुं भवति या गुरुं भवति दीर्घुकार कि ह्रस्वकार? गुरु शब्द अन्ते ह्रस्वकारः अस्ति। न द्वितीय विभक्ति एक वचने। द्वितीया विभक्ति एक वचने ह्रस्व भवति। आम् प्रथमा महोदय। ह्रस्व भवति। प्रथमा आम् द्विवचने दीर्घरूपम्। आम् महोदय। पुनश्च द्वितीया द्विवचने दीर्घरूपम्। गुरुः गुरु गुरवः गुरुं गुरु गुरून्। एवं यदि उच्चारणं शुद्धं कुर्मः तर्हि स्वयमेव स्पष्टं भविष्यति। रूपं स्मरामः। स्वमनसा अपि अत्र संस्कृतं तु पठन्ति तु स्वमनसा स्वटिप्पणी पुस्तिकायां रूपाणि कुत्रचित् पुस्तकात् निस्सार्य भवन्तः लिखन्तु। दिवा भवन्तः लिखन्तु। तत्र समयः यदा भवान् प्राप्नोति लिखतु। लेखनेन बहु किमपि स्मरणे आगच्छति अतः लेखन कार्यमपि भवेत्। पठतु। भक्तः देवं वन्दते भक्तः कं वन्दते? भक्तः देवं वन्दते। भक्तः देवं वन्दते। पुनश्च भक्तौ वन्देते। किमर्थं वन्देते? द्विवचनम् अस्ति अतः भक्तौ देवं वन्देते। पठतु अग्रे। भक्ताः देवं वन्दन्ते भक्ताः देवं वन्दन्ते। त्वं वन्दसे वन्दते त्वं वन्दसे त्वं देवं वा वन्दसे। वन्देते मध्ये देवं योजयतु।
पठतु। युवां युवां देवं वन्देते हम्म, यूयं देवं वन्द्यध्वे हाँ हाँ अहं देवं वन्दे हाँ, आवां देवं वन्दावहे वयं देवं वन्दामहे। हाँ उत्तमम्। श्रीरामं योजयित्वा पठतु। कः पठिष्यति? आम् वदतु। भक्तः श्रीरामं वन्दते हम्म, भक्तौ श्रीरामं वन्देते हम्म, भक्ताः श्रीरामं वन्दन्ते वन्दन्ते। त्वं श्रीरामं वन्दसे युवां श्रीरामं वन्देथे यूयं श्रीरामं वन्दध्वे अहं श्रीरामं वन्दे आवां श्रीरामं वन्दावहे वयं श्रीरामं वन्दामहे। उत्तम। तो एक बार हम केवलम धातु रूपम एव पठन्तु। अखिलेश जी पठतु। वन्दते वन्देते। आं महोदय। वन्दते वन्देते वन्दन्ते वन्दसे वन्देथे वन्दध्वे वन्दे वन्दावहे वन्दामहे। सुंदरम। लक्ष्मी देवी पठतु। वन्दते वन्देते वन्दत्ते वन्दन्ते। वन्दसे हाँ, वन्दन्ते वन्दसे वन्देथे वन्दध्वे हाँ, वन्दे वन्दाध्वे वन्दामहे। उत्तम। तो एवं वन्दते इति क्रिया रूपम कुत्रचित् प्रयोगं कर्तुं शक्नोति। भक्तः अस्ति, भक्तः स्थाने यदि भवान् करोति तो भवान् वन्दते। भक्तः स्थाने भवती करोतु तो भवती वन्दते। भवान् यानी पुल्लिंगे और भवती स्त्रीलिंगे। सः वन्दते, सः वन्दते, पुनः सा वन्दते, सः वन्दते, सा वन्दते। पुनः भक्तौ वन्देते, भक्तौ तौ वन्देते भक्तौ वन्देते अर्थात भक्तौ द्विवचने अस्ति। बालकः बालकौ बालकाः, पुरुषः पुरुषौ पुरुषाः, पुरुषाः भवन्तौ भवन्तः, भवन्तः भवती भवत्यौ भवत्यः, भवत्यः सा ते ताः, सः तौ ते। ते से विभिन्न रूपाणां प्रयोगं कुर्वः। कर्तृस्थाने कर्तृपदे भिन्न भिन्न कर्ता आगच्छति। तो सः तौ ते एक रूपम अस्ति, एक वचने द्विवचने बहुवचने। सः वन्दते, तौ वन्देते, ते वन्दन्ते। पुनः भवान् भवन्तौ भवन्तः, भवान् वन्दते, भवन्तौ वन्देते, भवन्तः वन्दन्ते। पुनः स्त्रीलिंगे भवती भवत्यौ भवत्यः, भवती वन्दते, भवत्यौ वन्देते, भवत्यः वन्दन्ते। तो एवं यथा मया उक्तं तथा एकवारं कर्ता परिवर्तनं करोतु। कर्तुः परिवर्तनं कृत्वा वाक्यं रचयतु। उर्मिला यादव। भक्तः एकवारं यथा लिखितमस्ति तथा वदतु, एकवारं परिवर्तनं कृत्वा वदतु, द्विवारं वदतु। उर्मिला यादव। सुषमा यादव अथवा कश्चित। जो लोग नहीं बोल पाए हैं ये न उक्तवन्तः। हाँ, श्याम सुंदर जी वदतु। भक्ता इत्यस्य स्त्रीलिंगे भक्ता भवति। आ मात्रा विद्यते। भक्ता वन्दते। भक्ता यथा बालिका भवति, बालिका बालिके बालिकाः। तरूपं चालयामः। भक्ता भक्ते भक्ताः। तो भक्ता वन्दते अर्थात एका महिला भक्ता वन्दते। भक्ते वन्देते। उत्तमम्। भक्तौ वन्देते अर्थात भक्तौ स्थाने भक्ते
तत्र भक्ते भवति स्त्रीलिंगे भक्ते वंदेते अर्थात द्वे महिले भक्ते वंदेते। पुनश्च बहवयः महिलाः भक्ताः वन्दन्ते। भक्ताः बहुवचन रूपं यादृशम् अत्र दृश्यते पुल्लिंगे अपि एतदेव रूपं स्त्रीलिंगे अपि एतदेव रूपं बहुवचने न भेदः। पुनः त्वं वन्दसे त्वं स्थाने न स्त्रीलिंग भेदः अस्ति न पुल्लिंग भेदः अस्ति। अर्थात मध्यम पुरुषे उत्तम पुरुषे लिंग भेदः समाप्तः केवल प्रथम पुरुषे लिंग भेदः आगच्छति। तो त्वं महिला अपि वदति त्वं महिलायाः कृते अपि वयं वदामः त्वं त्वं गच्छ बालिका अस्ति वयं वदामः त्वं गच्छ बालकः अस्ति तथापि वदामः त्वं गच्छ त्वं वन्दसे त्वं पठ महिला अपि अथवा पुरुष अपि त्वं वन्दसे द्वयं चलति। अहं वन्दे यदि पुरुषः अस्ति तथापि अहं परिवर्तनं न भवति। स्त्री अपि अस्ति स्वस्य कृते अहं वन्दे। पुल्लिंग भेदः केवल प्रथम पुरुषे अस्ति। पुल्लिंगे वदतु सः तौ ते स्त्रीलिंगे सा ते ताः भवान् भवन्तौ भवन्तः अथवा भवति भवत्यौ भवत्यः। तो पठतु मनमोहन जी पठतु। मनमोहन जी अस्ति मनमोहन कौशिक भक्ता वन्दते यथा लिखितम् अस्ति तथा पुनः परिवर्तनं कृत्वा वदतु। भक्तः वन्दते भक्तौ वन्देते भक्ताः वन्दन्ते मध्यम पुरुष त्वं वन्दसे युवां वन्देते यूयं वन्दध्वे उत्तम पुरुष अहं वन्दे आवां वन्दावहे वयं वन्दामहे। लभ धातु प्राप्त करना यथा बंधते यदि प्रयोगम स्मरणे अस्ति तथैव लभते अपि अस्ति। लभते लभेते लभन्ते लभसे लभेते लभध्वे लभे लभावहे लभामहे। शीघ्रं शीघ्रं कः पठति भूमिका पठित पठामि। जितेन्द्र जी पठतु। फलं लभते फले लभेते फलानि लभन्ते त्वं लभसे युवां लभेथे यूयं लभध्वे अहम लभे आवाम दिखाई नहीं दे रहा है अभावहे दिखाई नहीं दे रहा ऊपर से वयं लभामहे लभामहे लभे लभावहे लभामहे उत्तम पुरुषे अस्ति लभे लभावहे लभामहे। भूमिका पठतु। भूमिका इदानीं आं महोदय। फलं लभते फले लभेते फलानि लभन्ते त्वं लभसे युवां लभेथे यूयं लभध्वे अहं लभे आवां लभामहे वयं लभामहे। सुंदरम। तो फलम इति स्थाने तु परिवर्तनं कर्तुं शक्नुमः। मनुष्यः लभते मनुष्यः फलम लभते मनुष्य फल प्राप्त करता है। मनुष्यः स्वकर्मणः फलम लभते स्वकर्मणः मनुष्यः स्वकर्मणः फलम लभते फले लभेते फलानि लभन्ते इत्यादि। अहं लभे आवां लभावहे वयं लभामहे। अत्र पश्यतु मध्यम पुरुषे त्वं लभसे यथा रूपम् अस्ति
एक वचने त्वं लभसे, तो अत्र न लभसे परिवर्तनं भवति न त्वं परिवर्तनं भवति, सदैव त्वम् आगच्छति। मध्यम पुरुष से सदैव कर्ता रूपेण त्वम् आगच्छति एक वचने, युवाम आगच्छति द्विवचने, यूयम आगच्छति बहुवचने। तो अहम आवाम वयम अपि निश्चितम अस्ति, मध्यम पुरुषे अपि निश्चितम स्थानम, कर्ता निश्चित कर्ता भवति। त्वं विहाय त्वं त्यक्त्वा अन्यः कश्चित् यदि आगन्तुम् इच्छति आगन्तुं न शक्नोति, परन्तु फलम् इति स्थाने परिवर्तनं भवति। तत्र यथा किशन शर्मा आगच्छति तो किशन शर्मा यानं लभते, किशन शर्मा यानं लभते, फलं लभते त्यजतु नाम वदतु, रामः यानं लभते, बालकः यानं लभते, भक्तः फलं लभते, किमपि भक्तः पूर्यं लभते, एकादशी व्रतस्य फलं पूर्यं लभते। तो फले लभेते, फलानि लभन्ते, तो फलानि फलं फले फलानि कर्ता रूपेण अत्र दृश्यते, यानी प्रथमा अपि फलं फले फलानि भवति, द्वितीया अपि भवति। यदि द्वितीया प्रयोगं कुर्मः तर्हि कर्ता चिन्तनीयं, कर्ता चिन्तनीयः भवति। सुधां लभन्ते, मोहिन्याः सुधां लभन्ते, मोहिनी नाम अर्थात देवी अस्ति मोहिनी लक्ष्मी, सुधा अर्थात अमृतम, तो देवाः लभन्ते सुधां लभन्ते अमृतम लभन्ते। तत्र लिखितं भवति विद्यया अमृतं लभते अश्नुते, अश्नुते तत्र अश्नाति अर्थात किं भवति, अश्नुते प्राप्नोति, विद्यया अमृतम अश्नुते, तो फलं लभते, त्वं लभसे, अहम लभे, अहम उत्तमान् अंकान् लभे, परीक्षायाम अहम उत्तमान् अंकान् लभे। लक्ष्मी देवी पठतु किं लिखितमस्ति। फलं लभते, फले लभेते, फलानि लभन्ते, त्वलभसे, युवा लभते, युवं लभध्वे, अहं लभे, आवाम लभावे, वयं लभामहे। उत्तम। तो एक बारम कर्ता तो पृथक जानी, मध्यम पुरुष से त्वम आगच्छति, मध्यम पुरुष से बारम कर्ता स्मरण से आवश्यकता न भवति, एक बारम जानी त्वम युवाम यूयम, उत्तम पुरुष से हम आवाम सदा भवति, पुलिंगे अपि भवति स्त्रीलिंगे अपि भवति, परंतु प्रथम पुरुष से पुलिंग भेदः अस्ति, स्त्रीलिंग भेदः अस्ति, नपुंसकलिंग भेदः अस्ति, तो प्रथम पुरुष से पृथक पृथक भवति। यथा रेल यानम नपुंसकलिंगे अस्ति, तो रेल यानम गच्छति प्रथम पुरुष से, बालकः गच्छति, रामः गच्छति, अथवा सीता आगच्छति, किमपि कुर्मः, तो प्रथम पुरुष से कर्तृ पदे बारम परिवर्तनम, मध्यम पुरुष से स्थिर कर्ता, उत्तम पुरुष से स्थिर कर्ता, न लिंग परिवर्तनम न द्वितीय कर्ता आगच्छति। यथा कर्तात्रयम् अत्र अस्ति, कर्तात्रयम् अत्र अस्ति उत्तम पुरुष से, तो षड् कर्तारः अत्र सन्ति, षड् कर्तारः एव सदैव स्व स्थाने सदैव भवन्ति, परन्तु प्रथम पुरुषे सर्वदा परिवर्तनं भवति, एवं स्मरणे भवेत्। सेव धातु सेवने, सेवकः सेवते, स्वामी अस्ति स्वामिनं सेवते, सेवकः
स्वामिनं सेवते, सेवकौ सेवेते, सवते लिखितम् अस्ति, अशुद्धम् अस्ति, सेवेते, सेवकाः सेवन्ते, त्वं सेवसे, युवां सेवेथे, यूयं सेवध्वे, योद्वे अहं सेवे, आवां सेवावहे, वयं सेवामहे। लिखितं भवति न दूरभाष विभागे, अहर्निशं सेवामहे लिखितं भवति। सूक्तिः उद्घोषवाक्यानि, अहर्निशं सेवामहे, अहर्निशं रात्रिकालं, निशम अहन अर्थात दिन, तो दिन रात, अहर्निशं सेवामहे, तो वयं सेवामहे, तत्र कर्ता लुप्तः अस्ति, परंतु वयं जानीमः, वयं सेवामहे, हम हिंदी भाषा, आवाम हम दोनों, अहम मैं, अहम सेवे, अहम पितरम सेवे, अहम मातरम सेवे, अहम संस्कृत मातरम सेवे, अहम भारत मातरम सेवे, अहम देशम सेवे, अहम वयम देशम सेवामहे, आवाम देशम सेवावहे, ते सैनिकाः देशम सेवन्ते। खिद धातु, भगिनी बहिन, भगिन्यौ दो बहिने, भगिन्यः बहुसी बहिने, परंतु अत्र लेखने दोषः अस्ति, भगिनी लिखितम् अस्ति, ह्रस्व इकारः भवेत्, तत्र अत्र भगिनी ग आरंभे किं ह्रस्व इकारः, भागी गी ई अस्ति, इकारः नास्ति, अत्र लेखने दोषः अस्ति, तो जानातु। भगिनी भगिन्यौ भगिन्यः, पुनः सखी सख्यौ सख्यः, सखी खिद्यते, सखी उदासं भवति, दुःखम अनुभवति, तो खिद्यते, खिद धातु दुःखम, दुःखस्य अनुभवं करोति, सख्यौ खिद्येते, सख्यः खिद्यन्ते, त्वं खिद्यसे, त्वं किमर्थं खिद्यसे, युवां किमर्थं खिद्येते, यूयं किमर्थं खिद्यद्वे, अहं खिद्ये, अहं न खिद्ये, न अपि योजयितुं शक्नुमः, अहं न खिद्ये, आवां खिद्यावहे, वयं न खिद्यामहे, किमपि वाक्यं वदतु। अग्रे चलामः। ईक्ष धातु, ईक्ष अर्थात निरीक्षणं करोति, जितेन्द्र मिश्र, खिद शब्दस्य अर्थः दुःखस्य अनुभवं, दुःखस्य अनुभवं करोति, खिद्यते, खिद्यते अर्थात दुःखम् अनुभवति, माता खिद्यते, पुत्रः न आगच्छति, अतः माता खिद्यते। चित्रम ईक्षते अर्थात निरीक्षणं करोति, निरीक्षते, अवलोकनं करोति, पश्यति, चित्रम पश्यति, चित्रम ईक्षते, चित्रे अर्थात द्वे चित्रे, ईक्षेते, पुनश्च चित्राणि ईक्षन्ते, त्वं ईक्षसे, त्वं किम् ईक्षसे, युवां किम् ईक्षेथे, यूयं किम् ईक्षध्वे, अहम् एकं चित्रम् ईक्षे, अहम् एकं चित्रम् ईक्षे। पठतु, उत्तम पुरुषे पठतु। चित्रं महोदय, वदतु। अहम् एकं चित्रम् इच्छे, दीर्घकाल पर्यन्तं उच्चारणं भवेत्। ईक्षे, ईक्षे,
इच्छावहे वयम चित्रम इच्छामहे चित्राणि इच्छामहे तो तत्र न आवश्यकम् अस्ति कि चित्राणि वदामः अथवा चित्रं वदामः सर्वं सत्यं चित्रम् अपि आम्। सत्यं चित्राणि अपि सत्यं कारणम् अस्ति तत्र तु कर्मरूपेण आगच्छति द्वितीयारूपेण मध्ये आगच्छति तद्वितीया एकवचनं भवतु अथवा द्विवचनं अथवा बहुवचनं यदि अहं चित्रद्वयम् ईक्षे तर्हि अहं चित्रे ईक्षे अर्थात अहम एकं चित्रम् ईक्षे अहम द्वे चित्रे ईक्षे अहम बहूनि चित्राणि ईक्षे छानि तो मध्ये कर्म रूपेण यत् किमपि आगच्छति ते एकवचने भवतु तदपि सत्यं बहुवचने आगच्छतु तदपि सत्यं द्विवचने आगच्छतु तदपि सत्यं परंतु न अहम परिवर्तनं प्राप्नोति न ईक्षे परिवर्तनं प्राप्नोति तो यथा ईशान कुमार शुक्ला ईक्षे यदि अहम ईशान कुमार शुक्लम ईक्षे मध्ये कर्म करोमि अहम ईक्षे कम ईक्षे ईशान कुमार शुक्लम ईक्षे अहम उर्मिला यादवम ईक्षे अहम हर्ष पाण्डेयम ईक्षे तत् मध्ये द्वितीया करोतु वाक्यं वदतु विनोद कुमार जी वदतु एक वाक्यं कश्चित् वदेत् हर्ष आम् महोदय वदतु कश्चित् वदतु अहम रोहित पांडेय ईक्षे ईक्षे पाण्डेयम् पांडेयम यथा बालकं द्वितीया भवति तो पाण्डेयम् मिश्रं त्रिपाठिनम् तो ईक्षे अर्थात दर्शनं करोमि ईक्षे अर्थात दर्शनम् अथवा पश्यामि अहम पश्यामि इति अर्थ अहम ईक्षे अर्थात अहम पश्यामि पश्यामि वदामि अहम आम्रम ईक्षे अहम आम्रफलम ईक्षे अर्थात स्पृहा भवति लोभः भवति अहम मधुरम आम्रफलम पक्वम आम्रफलम ईक्षे उत्तमं तो वाक्य निर्माणं कुर्वन्तु यदा पीडीएफ गच्छति तदा वाक्यानि अपि रचयन्तु रूपमपि स्मरतु तदा ज्ञानं वर्धते अभ्यासेन अस्माकं ज्ञानं वर्धते वर्धते वर्धेते वर्धन्ते ईक्षते इच्छेते इच्छन्ते ज्ञानं कुत्र अस्ति नपुंसकलिङ्गे अस्ति चित्रं नपुंसकलिङ्गे अस्ति परंतु कर्ता रूपेण अस्ति पागल के लिख नहीं पा रहे हो चित्रम ईक्षते ज्ञानम ईक्षते तो चित्रम ईक्षते कः ईक्षते कर्ता नास्ति हर्ष पाण्डेयः कर्ता अभवत् हर्ष पाण्डेयः एकं चित्रम् ईक्षते रोहित पाण्डेयः एकं चित्रम् इच्छते दूरदर्शनम् ईक्षते चलच्चित्रं श्याम सुंदरः चलच्चित्रम् ईक्षते इच्छते अर्थात पश्यति मिलिंद कौलापुरे अत्र पटलं संगणकस्य पटलं ईक्षते वृद्धधातु वर्धनं भवति बालः वर्धते शिशुः आरंभे तु लघु भवति पुनः शनैः शनैः वर्धते
तो बालः वर्धते, वृक्षः अपि आरंभे लघुरूपं पुनः वर्धते, बालौ वर्धेते बालाः वर्धन्ते, त्वं वर्धसे युवां वर्धेथे यूयं वर्धध्वे, अहं वर्धे, अहं निरन्तरम् अग्रे वर्धे, आवां वर्धावहे वयं वर्धामहे। तो वर्तमान काले लट् लकारे रूपाणि स्मरामः। पठतु। वर्धते अर्थात वृद्ध धातु पढ़ने अर्थ में अर्थात वर्धनम भवति, वर्धन्ति प्राप्नोति, पढ़ा वृद्धिं प्राप्नोति, वृद्धि भवति, वर्धते अर्थात वृद्धि भवति, बालस्य वर्धनम बालस्य वृद्धिः भवति, बालः आरंभे शिशुः अस्ति, पुनः तस्य वृद्धि भवति, तो बालः वर्धते, बालः वर्धते शनैः शनैः वर्धते, पश्चात युवकः भविष्यति, युवकः भविष्यति, पश्चात अग्रे चलित्वा वृद्धः अपि भविष्यति, तु वर्धते, निरन्तरं वर्धते। अस्माकं केशाः वर्धन्ते, अस्माकं केशाः अहर्निशं वर्धन्ते, अस्माकं नखाः मृत्युपरान्त अपि वर्धन्ते, तो बालाः वर्धन्ते, तो वृद्ध धातु। सह धातु सहनं करोति श्रमिकः सहेते सहते। पठतु मनमोहन जी, पठतु। श्रमिक सहते, श्रमिको सहेते, श्रमिकाः सहन्ते, त्वं सहसे युवां सहेथे यूयं सहध्वे, अहं सहे आवां सहावहे वयं सहामहे। श्रमिकः कष्टं सहते तदा कार्यं करोति। किमस्ति सहते अर्थात कष्टं, कष्टस्य सहनम् अनुभवं करोति, सहनं भारं सहते, गर्धभः भारं सहते, वस्त्राणां भारं भवति, रज्जकः भवति, गर्धभः भवति, तो गर्धभस्य पृष्ठे बहु भारः, भारं सहते। तो श्रमिकौ सहेते, यथा श्रमिकः गोड़ी, गोड़ी अर्थात बोरा, एक गोड़ी शिरसि धरति, पुनश्च तस्य भारः सहते, तस्य कष्टं सहते। त्वं सहसे अहं सहे, अहं न सहे, यदा हिंदी भाषा में मैं बर्दाश्त नहीं करूंगा, नहीं करता, अहम न सहे, अहम सहे, मैं सहता हूं, वयम सहामहे, वयम कटुवचनम अपि सहामहे, परंतु यदा किमस्ति आधिक्यं भवति तदा वयं न सहामहे। शुभ धातु सुशोभित, सुशोभितः भवति, चंद्रः शोभते, कुत्र आकाशे, चंद्रः चंद्रं विना रात्रिः न शोभते, चंद्रं विना रात्रिः न शोभते, आकाशः न शोभते, चंद्रौ अर्थात द्वौ चंद्रौ शोभेते, चंद्राः शोभन्ते, बहवः चंद्राः शोभन्ते। त्वं शोभसे, त्वं शोभसे, सभायां शोभसे, अहं मंचे शोभे, वयं मंचे शोभामहे, देवः मंदिरे शोभते, देवः कुत्र शोभते,
उत्तरं ददातु। देवः देवः सुन्दर मन्दिरं शोभते। शुभ धातु सुशोभितं भवति, अलंकृतं भवति, अलंकरणं सुशोभितं भवति। तो चंद्रः शोभते, चंद्रौ शोभेते, चंद्राः शोभन्ते। तो एक बार पठतु। ब्रिजेंद्र मिश्रा जी पठतु। चंद्रः शोभते। जी। चंद्रः शोभते, चंद्रौ शोभेते, चंद्राः शोभन्ते, त्वं शोभसे, युवां शोभेथे, युवं शोभध्वे, अहं शोभे, आवां शोभावहे, वयं शोभामहे। उत्तम। ये संस्कृतज्ञाः भवन्ति ते सभायां शोभन्ते। सर्वे संस्कृतज्ञाः सभायां शोभन्ते। पंडिताः शोभन्ते। त्वं शोभसे, आवां शोभावहे। तो अर्थात अस्माकं शोभा वर्धते। शुभ धातु शोभा, हिंदी भाषा में शोभा, अस्माकं शोभा वर्धते। चंद्रः आगच्छति आकाशे, तु 27 नक्षत्राणि सन्ति अथवा 28, तो नक्षत्राणि न तादृशं प्रकाशं कुर्वन्ति। चंद्रः एकः चंद्रः प्रकाशं करोति, अतः चंद्रः शोभते। लज्ज धातु बधु लज्जते, लज्जेते, लज्जन्ते, लज्जसे, लज्जेथे, लज्जध्वे, लज्जे, लज्जावहे, लज्जामहे। तो एवं रूपम अपि स्मरणीयं। बहु शनैः शनैः वयं चलामः, बहु पाठः न पूर्णः भवति। कंप धातु चोराभयात् कंपते, आरक्षकात् कंपते। आरक्षक अर्थात सिपाही, आरक्षक आगच्छति, चोरः कंपते। चोरः आरक्षकं दृष्ट्वा कंपते, चोरौ आरक्षकं दृष्ट्वा कंपेते। चोराः आरक्षकं दृष्ट्वा अथवा आरक्षकाणां यानं दृष्ट्वा, आरक्षकाणां यानं दृष्ट्वा कंपन्ते। कंपते, वृक्षः कंपते, झंझावात आगच्छति, तत्र वायुः वेगेन प्रवहति, तदा वृक्षाः कंपन्ते, वृक्षाणां शाखाः कंपन्ते। त्वं कथं कंपसे, त्वं किमर्थं कंपसे, त्वं भयं न करोतु, त्वं भयं न कुरु, त्वं किमर्थं कंपसे। पृथिवी कंपते। भूकंप काले किं भवति? पृथिवी कंपते। यदा भूकंपः आगच्छति तदा संपूर्णा पृथिवी कंपते। वयं शीतकाले कंपामहे। शीतकालं न, शीतकाले कंपामहे। अथवा शीतकारणात् शैत्यम् अनुभवामः। यदा वयं शैत्यम् अनुभवामः तदा बहु शैत्यकारणात् वयं कंपामहे। तो एवं अभवत्। शान्तिमन्त्रं वदामः, पुनश्च अग्रे अग्रे चलामः। मोदी समय को बात ज्ञाती नहीं होगी, 8 बज गए पढ़ते पढ़ते। उत्तमं। यदि ध्यानेन पठामः तर्हि समयस्य आभासः न भवति। चलतु, शान्तिमन्त्रं वदतु। अहं महोदय प्रथम पंक्ति अहं वदामि, सर्वे मिलित्वा वदामः। सर्वे भवन्तु सुखिनः, सर्वे भवन्तु सुखिनः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखात् भवेत्। ॐ शान्ति शान्ति। नमो नमः महोदय। नमो नमः महोदय। पुनर्मिलामः। महोदय प्रमाण पत्र कब तक आएंगे? प्रमाण पत्र
पश्चात यदा सर्वेषाम् आगच्छति एतावत् पर्यन्तं न आगच्छत्। एकमासः अपि समयः अपेक्षते। परीक्षा उपरान्त एकमासः अपि भवितुमर्हति। अग्रिममासे प्राप्नोति। एवमपि यदा आगच्छति सर्वेषां ईमेल द्वारा गच्छति। तेषां सन्देशमाध्यमेन एव। अस्तु, नमो नमः, पुनर्मिलामः। बहुकाल पर्यंतम राधा शर्मा पठत। 2 मिनट, ये ना नहीं रुकती थी, आज रुकी। क्या गड़बड़ी था कुछ की ऐसे ही? गड़बड़ी है, यहाँ बैठा दिए हो तुम लोग और मोहल्ला को सब हल्ला आ रहा है, इसी में जा रहा है। नहीं लगाएगा यही सब जोर जोर से बोलेंगे, सब आवाज आएगी। ये तो मेरा जगह है पढ़ने वाला। कल से आप उस रूम में जाएंगे। जब तक मेरा आगे पढ़ने में आता है तब तक उससे कह दो जो करना करके जल्दी। क्या करता है वो पता नहीं, कुछ क्या दबाता है, इसको दबाता है।